अथ श्रीदारिद्र्यदहन श्रीशिवस्तोत्रं विश्वेश्वराय तारणाय कर्णामृताय शशिशेखर धारणाय कर्पूरकान्तिधवलाय जटाधराय दारि शिवाय गौरी प्रि रजनीशकलाधराय काय भुजगाधिकणा गंगाधराय गजराज विमथनाय दारिद्र्य शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवभस्मविलेपनाय भातेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय य हेमांशुकाय भुवनत्रय मण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखधनाय दमः भानुप्रियाय भवसागरतारणाय कालान्तकाय कमल पूजिताय नेत्रत्रयाय शुभलक्षण लक्षिताय दारिद्र्यदुःखदनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णा पुण्येषु पुण्यभरिताय सुरार्चिताय नमः शिवाय मुक्तेश्वराय फलदाय ्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन् नित्यं स हि स्वर्गमवाप्नुयात् इति श्रीवसिष्ठविरचितं दारिद्र्यदहनशिवस्तोत्रं सम्पूर्णम्